श्रीमद्भगवद्गीதை अथ सप्तदशोऽध्यायः श्रद्धदात्रयविभागयोगम्। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमागो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति सत्ता देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सद्भानुरूपा सत्त्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यश्रद्ध स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् दूतगणां चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ता कामरागबलान्विताः कर्षयन्त शरीरस्थं बोधग्राममचेतसः। मां चैवान्धशरीरस्थं तान् विद्यासुरनिश्चयान् आगरस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुषत्वबलारोग्य सुखप्रीतिविवर्धनाः रस्यास्तिक्ता स्थिराकृत्या आहारा सात्विकप्रियाः। खड्वं ललवनात्युष्ण तीक्ष्ण रूक्षविदाहिनः आहारा राजसस्येष्टा दुःखचौकामयप्रदाः। यादयामं कदरसम्बोधिपर्युषितं च यत् उच्छिष्टमपि सामेत्यं भोजनं तामसप्रियम्। अबलाकाङ्क्षिभिर्यज्ञो विदृष्टो युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अपि संताय तु बलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरु प्राज्ञ भोजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च चारीरं तपमुच्यते। अनुद्वेगकरं भाग्यं सत्यं प्रियहितं च यत् स्वाध्यायाक्षणं चैव वाङ्मयं तपमुच्यते। मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अबलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानभोजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः।